नमो अरिहन्तानां नमो सिद्धानां नमो आर्याणां नमो वज्रायाणां नमो लोयसवासाऊनां। ओम नमः सिद्धिभ्य, ओम नमः सिद्धिभ्य, ओम नमः सिद्धिभ्य। श्री वीतरागाय नमः। ओम नमो अर्हते भगवती श्रीमती श्रीमत्पार्श्वतीर्थंकराय द्वादशगणपरवेष्टिताय शुक्लध्यान पवित्राय सर्वज्ञाय स्वयंभुवे सिद्धाय बुद्धाय परमात्मने परमसुखाय त्रैलोक्यमहिताय अनन्तसंसारचक्रपरिमर्दनाय अनन्तदर्शनाय अनन्तज्ञानाय अनन्तवीर्याय अनन्तसुखाय सिद्धाय बुद्धाय त्रैलोक्यवशङ्कराय सत्यज्ञानाय सत्यब्रह्मणे धरणेन्द्रफलामण्डलमण्डिताय ऋषियारिका श्रावक श्राविका प्रमुख चतुसङ्गोपद्रविनाशनाय घातिकर्मविनाशनाय घातिकर्मविनाशनाय अपवायमस्माकं मृत्यु अतिकामां रतिकामां क्रोध अग्नि सर्वशत्रुभाव सर्वोपसर्ग सर्वविघ्नं सर्वभय सर्वराजभय सर्वचौरभय सर्वद्रष्टभय सर्वरोगभय सर्वात्मकभय सर्वपरमन्त्र सर्वशूलरोग सर्वक्षयरोग सर्वकुष्ठरोग सर्वगृहरोग सर्वनरमारी सर्ववृक्षमारी सर्वगलमारी सर्वपत्रमारी सर्वपुष्पमारी सर्वफलमारी सर्वराष्ट्रमारी सर्वदेशमारी सर्वविषमारी सर्ववेतालशाकिनिभय सर्ववेदनीय सर्वमोहनीय सर्वकर्माष्टक। ओम सुदर्शन महाराज चक्र विक्रम तेजबलम शौर्य वीर शांती सर्वजनानंदना सर्वभव्यानंदना सर्वगोकुलानंदना सर्वग्राम नगर केट कर्वट मटंब पतन द्रोणमुख सौवानंदना सर्वलोकानंदना सर्वदेशानंदना। श्री कुलचाराम से अष्टाबाद बद्रीनाथ होते हुए श्री तरुण सागरम गाजियाबाद दिल्ली की ओर अहिंसा संस्कार पद यात्रा भारत गौरव साधना महोदय आचार्य श्री 108 अंतर्मना प्रसन्न सागर जी महाराज सौम्य मूर्ति श्री 108 पीयूष सागर जी महाराज सत्संग पद विहार निर्विघ्न संपन्न हेतु शांतिधारा पुण्यार्जक परिवार श्रीमान कन्हैयालाल जी धनराज जी शांतिलाल जी कांतिलाल जी मांतिलाल जी प्रकाश जी पदम जी प्रवीण जी समस्त झांझरी परिवार हैदराबाद निवासी श्रीमान राजेश जी बाड़े इनके शीघ्र स्वास्थ्य लाभ हेतु मंगल कामना। आज के शांतिधारा करता परिवार श्रीमान नंदलाल जी देवेंद्र कुमार जी सुमित जी कोमल जी इशिका तन्मय इनके स्वास्थ्य लाभ हेतु मंगल कामना। समस्त बाकलीवाल परिवार हैदराबाद निवासी जितेश नेहा श्रीमान जितेश जितेश नेहा जैन सगुन जैन जितेश नेहा जैन शगुन जैन परिवार श्रीमान बाबूलाल जी अजय जी विजय जी एवं समस्त टोलिया परिवार हैदराबाद सकल दिगंबर जैन समाज हैदराबाद सिकंदराबाद नमोकार महिला मंडल हैदराबाद समस्त कुलचाराम मंदिर ट्रस्ट कमिटी सर्व दुःखानाना the the पच पच कुटुकुट शीघ्रं शीघ्रं यः सुखं त्रिषु लोकेषु व्याधिव्यसनवर्जितम् अभयं शिवम् आरोग्यं स्वस्तिरस्तु विधीयते। शिवमस्तु शांतिरस्तु तुष्टिरस्तु पुष्टिरस्तु कल्याणमस्तु आरोग्यमस्तु आयुष्यमस्तु धनधान्य समृद्धिरस्तु। पद्मप्रभु चंद्रप्रभु वासुपूज्य मल्लिवर्धमान पुष्पदंत शीतलमणि सुरत्ने मिनाथ पार्श्वनाथ इति बुन्मा इत्येन मन्त्रेण नवग्रहार्थं गन्धोदकधारावर्षणम्। ॐ ह्रीं श्रीमन्तं भगवन्तं कृपालसन्तं वृषभादि महावीरापर्यन्तं चतुर्विधितीर्थङ्कर परमदेव नमाद्य नमाद्य जम्बूदीपमे भरतक्षेत्रे आर्यखण्डे भारतदेशे तेलङ्गाना प्रान्ते कुलचराम नाभिनगरे मासपुरम् उत्तम मासी भाद्रपद मासी कृष्णपक्षी तिथि तेरस वार गुरुवार वासरे मणियारिकनाम श्रावक श्राविकानां सकल कर्मक्षयार्थं भगवान जी की शांतिधारा करोमि ते। ओम ह्रीं त्रिशांतिनाथाय जगच्छान्तिकराय सर्वोपद्रव शांतिं गुरु नमः स्वाहा। ओम ह्रीं त्रिशांतिनाथाय जगच्छान्तिकराय सर्वोपद्रव शांतिं गुरु नमः स्वाहा। ओम ह्रीं त्रिशांतिनाथाय जगच्छान्तिकराय सर्वोपद्रव। शान्तिं कुरु कुरु नमः स्वाहा। सम्पूज्यकानां प्रतिपालकानां यतेन्द्रसामान्यबोधनानां यतश्च राक्षसपुरस्सराज्ञां करोतु शान्तिं भगवान् जिनेन्द्रं, करोतु शान्तिं भगवान् जिनेन्द्रं, करोतु शान्तिं भगवान् जिनेन्द्रं। जय बोलो शांतिनाथ भगवान की। मम हृदय की बगिया में तव गुण की बहार आई, कर्मों की सेना भी पूजन से भग जाए, अनर्घ्य पद देना मिल जाए मुझे मुक्ति, कुलचाराम के पारसनाथ हमें दो ऐसी शक्ति, हम पारस बन जाए, करु तव पद की भक्ति। ओम ह्रीं श्री कुलचाराम के पार्श्वनाथ जिनेन्द्राय अनर्घ्य पद प्राप्ताय अर्घ्यं निर्वपामिति स्वाहा।